महा अश्ववाहनाय विद्महे सूर्यपुत्राय धीमहि तन्नो श्रीमन्तः प्रचोदयात् यो आञ्जनेयाय विद्महे पवनपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् यो कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गे प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
मनुष्यो मन प्रसादेनो भविष्यति न संशया सर्वबाधाप्रशमनम् त्रैलोक्यतिलेश्वरी एवमेव पराकायो मदहरैर्विनाशनम् विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनस्वरू रूपं देहि जयं देहि यतो